वेलकम टू ईपीजी पाठशाला। ईपीजी पाठशालायां सर्वेभ्यः हार्दं स्वागतं व्याहरामः। मम नाम जे रामकृष्णः इति तिरुपतिस्थ राष्ट्रीय संस्कृत विद्यापीठस्य व्याकरण विभागे आचार्योऽस्मि। सम्प्रति लघुशब्देन्दुशेखरे स्त्रीप्रत्यय प्रकरणम् अव्ययीभाव प्रकरणं च समाश्रित्य यद्दशमं पत्रं प्रवर्तते तत्र समासांत सूत्रशेष तदुत्तर सूत्रद्वय विचारः इत्येनं शीर्षकम् आश्रित्य मम पाठः प्रचलिष्यति। अस्य पाठस्य मुख्याः अंशाः सन्ति विग्रहवाक्यदशायामेव समासान्तानां प्रवृत्तिः इति। समासांत सूत्र विचारावसरे अन्ते ये प्रधानांशाः सन्ति तेषु अयमपि कश्चन प्रधानांशः विग्रहवाक्यदशायामेव समासान्तानां प्रवृत्तिः इति। ततः अव्ययीभावे शरत्प्रभृतिभ्यः इति सूत्रार्थविचारः। अन्ते गिरेश्च सेनकस्य इति सूत्रार्थविचारः। एतेषां त्रयाणाम् अंशानां पाठनात् परं पाठस्य सारः इत्यंशे चर्चितानाम् अंशानां संग्रहेण निरूपणं क्रियते। अतीते पाठे संख्यावंश्येन इत्यत्र त्रिमुनि इति तत्सूत्रस्य उदाहरणं भवितुं नार्हति इति नागेशोपाध्यायैः स्वीयः सिद्धान्तः प्रदर्शितः। अतः तिष्ठद्गु प्रभृतिगणे एव त्रिमुनि द्विमुनि इत्यादीनां पाठः कर्तव्यः इति तत्सिद्धान्तः। तदनन्तरं नदीभिश्च इति सूत्रे बहुवचनग्रहणस्य प्रयोजनं विचारितं। तत्रैव सप्तगोदावरम् इत्येव रूपं सिद्ध्यति इति कैयटादीनां यः आशयः सः तत्र निराकृतः। सप्तगोदावरम् इत्यादीनाम् असाधुतैव इति प्रतिपादितम्। तदनु अन्यपदार्थे च संज्ञायाम् इति सूत्रार्थविचार अवसरे नित्यसमासत्वविचारः तत्र किञ्चिदिव विहितः। ततः परम् अन्ते समासान्ताः इति सूत्रार्थविचार अवसरे अलौकिकविग्रहवाक्ये एव समासान्तानां प्रवृत्तिः इति। तत्र समासशब्दः अलौकिकविग्रहवाक्यपरः इत्यत्र भाष्यप्रामाण्यं च प्रदर्शितम्। द्वित्रिभ्यां पादन्मूर्धसु इति सूत्रस्थभाष्यस्य एकदेश्युक्तित्वेन तस्य ग्रहणं नास्ति इति। अनया रीत्या चतुर्णां सूत्राणाम् अर्थः विचारितः अतीते पाठे। सम्प्रति अस्मिन् पाठे समासार्थं कृतं विग्रहवाक्यमपि समासपदत्वेन गृह्यते इत्यंशः। अव्ययीभावे शरत्प्रभृतिभ्यः शरदादिगणे झयन्तपाठप्रयोजनं नाम अव्ययीभावे शरत्प्रभृतिभ्यः इति सूत्रेण टच् प्रत्ययः विधीयते। तत्र शरदादिगणे झयन्तानां पाठस्य का आवश्यकता? कुतः इत्युक्ते झयः इति सूत्रेणैव तत्र टच् सिद्ध्यति, पुनः शरदादिगणे तेषां प्रवेशस्य का आवश्यकता इत्यंशः विचारयिष्यते। तदनु प्रतिपरसमनुभ्योक्षणः इति गणसूत्रार्थः विचार्यते। ततः पश्चात् परोक्षशब्दप्रक्रिया प्रदर्शनम्। अन्ते गिरेश्च सेनकस्य इति सूत्रे सेनकग्रहणं पूजार्थम् इति दीक्षितमहाशयेन उक्तम्। नागेशोपाध्यायः वदन्ति सेनकग्रहणं पूजार्थमपि, पूजार्थमेव इति न पूजार्थमपि। कथम् एवं रीत्या निरूपणम् इति चेत् अन्यतरस्यामिति पूर्वसूत्रादेव अनुवृत्तिसम्भवे सेनकग्रहणं पूजार्थम् इति दीक्षिताशयः। अयं नागेशोपाध्याय महाशयः वदति अन्यतरस्यामिति पदस्य अनुवृत्तिः अत्र न, कुतः स्वरितत्वाभावात्। अतः
गिरेश्च वा इत्येव वक्तव्ये सेनकग्रहणं पूजार्थमपि इत्येव तत्र वक्तव्यम्। अस्मिन् प्रसंगे स्वमरूपं शब्दस्य आशब्दसंज्ञा इति सूत्रप्रत्याख्यानप्रकारः तत्र प्रदर्शयिष्यते। समासान्तशब्दे अन्तशब्दश्चरमावयववाची नाम समासान्तः इति यः शब्दः वर्तते तत्र अन्तशब्दः चरमावयववाचकः इति निरूप्यते। अन्तशब्दश्चरमावयववाची स च समुदायावयवः। अयं समासान्तः उत्तरपदस्य अवयवः इति कैयटादीनां मतं, तथा न सम्पूर्णस्य समुदायस्य अवयवः। अत एव उपशरदम् इत्यत्र नाव्ययीभावात् इति अव्ययानाम् इति टिलोपाभावश्च सिद्धः। पूर्वभागस्य अव्ययीभावत्वाभावेन अनव्ययत्वात् यत्तु कैयटेन गोस्त्रियोरिति सूत्रे समासान्तपदस्य समासार्थविग्रहवाक्यस्थ उत्तरपद लक्षणया उत्तरपद अवयवत्वम् उक्तम्, तथा स्वरूपसूत्रे उक्तम् उत्तरपदावयवत्वम् इत्यपि भाष्यकारस्य मतम् इति कैयटेन उक्तम्। तन्न फलाभावात् द्विपुरी इत्यादौ स्त्रीत्वस्य लोकतः सिद्धेः लिंगमशिष्यं लोकाश्रयत्वात् लिंगस्य इति भाष्येण लिंगप्रकरणस्य नियमार्थत्वाभावबोधनात्। अतएव परवल्लिंगम् इति सूत्रसत्त्वेपि द्विनावम् अर्धकारम् इत्यादौ नपुंसकत्वसिद्धिः। पंचराजम् इत्यादावपि तत्प्रवृत्त्यापत्तौ अकारान्तोत्तरपदः द्विगुः स्त्रियामिष्टः इत्यत्र उत्तरपदग्रहणस्य व्यर्थत्वापत्तिश्च। इत्येवं नागेशोपाध्यायस्य पंक्तयः शेखरे सन्ति। सम्प्रति एतासां पंक्तीनां विवरणं दीयते। समासान्तः इत्यत्र अन्तशब्दः चरमावयववाचकः। अत्र अमरकोशवाक्यं पश्यामः। अंतो जघन्यं चरमम् अन्त्यपाश्चात्यपश्चिमम् इति। अतः अन्तः जघन्यं चरमम् अन्त्यं पाश्चात्यं पश्चिमम् एते सर्वेपि पर्यायाः। एतावत् किं जातम्? अस्मिन् अमरवचने अन्तः इति चर्मः इति च पर्यायत्वेन उक्तौ। अतः समासान्ताः इत्यत्र अन्तशब्दः चर्मावयववाचकः। अतएव इत्युक्ते अन्तशब्दस्य चर्मावयववाचित्वादेव उपशरदम् इत्यत्र अव्ययीभावे शरत्प्रभृतिभ्यः इति टच् प्रत्ययः प्रवर्तते। कथम् इति चेत् तत् सूत्रार्थः कः इति चेत् शरदादिभ्यः टच् स्यात् समासान्तः अव्ययीभावे इति तत् सूत्रार्थः। यथा उपशरदं शरदः समीपम्, अत्र जावृते श्रूयतां प्रक्रिया। शरदः समीपम् इत्यर्थे अव्ययं विभक्ति इत्यादिना सूत्रेण सामीप्ये अर्थे अव्ययीभाव समासे कुर्ते उपशब्दस्य उपसर्जन संज्ञायां पूर्णिपाते च उपशरद इति स्थिते अव्ययीभावे शरत्प्रभृतिभ्यः इति सूत्रेण टच् प्रत्ययः क्रियते उपशरद। अयं च टच् प्रत्ययः सम्पूर्णस्य समासस्य अन्तावयवः। अतएव तस्मात् न उपशरद इति अव्ययीभावात् यः सुप् विहितः नाव्ययीभावादतोऽन्तं पञ्चम्याः इति सूत्रेण सुपः लुकं बाधित्वा अमादेशः प्रवर्तते इति प्रक्रिया। इदानीं जागृते विलोक्यताम्। अमादेशः कदा प्रवर्तते? नाव्ययीभावात् अतोऽन्तं पञ्चम्याः। अदन्तः यः अव्ययीभावः समासः अदन्तं यत् उत्तरपदम् इति तत्र नोक्तम्। अदन्तः यः अव्ययीभाव समासः इत्यर्थः स्य सत्वादेव अदन्तत्वात् परत्वेन तत्र सुस्थाने अमादेशः इति नाम सम्पूर्णस्य समासस्यैव अयम् अन्तावयवः भवति
न तु उत्तरपदावयवः इत्यत्र इदमेकं प्रमाणं। किञ्च अत एव अव्ययानां भमात्रे टिलोपः इति टिलोपः अत्र न प्रवर्तते। कथम् इति चेत् अव्ययानां भमात्रे टिलोपः इति वार्तिकम्। नाम अव्ययीभावश्च इति सूत्रेण उपदशा इत्यस्य अव्ययत्वं टजन्तस्यैव वर्तते, न तु टचि परे पूर्वस्य। तथा च पूर्वस्य अव्ययत्वाभावेन तत्र टिलोपः न प्रवर्तते। एषा प्रक्रिया जागृत्य विलोकनीया। पुनरपि वदामि। इदानीम् अव्ययानां भमात्रे टिलोपः इत्यनेन कुतः अत्र टिलोपः न भवति इति चेत् भमात्रे इत्युक्ते भसंज्ञा यत्र वर्तते। भसंज्ञा नाम किं? यचुभं। यादिषु अजादिषु कप्रत्यादिषु स्वादिषु परेषु पूर्वं भसंज्ञं स्यात्। इदानीम् अव्ययीभावस्य इत्यव्ययत्वं टजन्तस्यैव अस्ति, न तु टच् परतः इति हेतोः। तत्र टच् प्रत्यय परत्वाभावात्, यतोहि सोऽपि समासान्तत्वेन नाम प्रातिपदिक अवयत्वेन जातः, टच् परत्वं नास्ति इति हेतोः अत्र भसंज्ञानिमित्तकः टिलोपः न प्रवर्तते। एवं स्थिते अत्र कैयटोपाध्यायाः कथम् अभिप्रयन्ति इति चेत् गोस्त्रियोरिति प्रसूत्रे प्रदीपे नाम गोस्त्रियोर्विसर्जनस्य इति सूत्रभाष्यव्याख्यावसरे प्रदीपे उक्तं समासान्तः उत्तरपदचरमावयवः इति। एवं स्वरूपसूत्रे स्वरूपाणामेकशेषविभक्तौ इति प्रदीपे च समासार्थस्य उत्तरपदस्य अन्ताः समासान्ताः इत्यवरीत्य सूत्रद्वयस्थं यद्भाष्यं तद्व्याख्यावसरे कैयटोपाध्यायेन उत्तरपदस्य चरमावयवत्वेन समासान्ताः उक्ताः। अत्र उद्योतकारः अभिप्रैति एवं विधं भाष्यं न दृश्यते इति चिन्त्यमिदम्। नाम कैयटोपाध्यायानाम् आशयः कः इत्युक्ते भाष्यकाराणां सः आशयः इति। यस्तु भाष्यकाराणाम् आशयः नास्ति, कः आशयः नास्ति? समासान्तः उत्तरपदस्य अवयवः भवति इति भाष्यकाराणाम् आशयः नास्ति, किन्तु स्वीयम् आशयं भाष्यकारस्य शिरसि संस्थाप्य कैयटोपाध्यायेन एवं रीत्या उक्तम् एवं विधं भाष्यं न दृश्यते इति चिन्त्यमिदम्। तथा च समासान्तः उत्तरपदस्य अवयवः न भवति, किन्तु सम्पूर्णस्य समासस्य अवयवः इति उद्योतकाराणाम् आशयः। एवं स्थिते अत्र प्रश्नः समासान्तस्य उत्तरपद अनवयवत्वे नाम दीक्षितमतयो युज्यते इति अत्र आक्षेपः। समासान्तस्य उत्तरपद अनवयवत्वे द्विधुरी शब्दस्य स्त्रियां प्रयोगो न स्यात्। कथम् इत्युक्ते वस्तुतः धुर् इति शब्दः ऋक्पूरब्धुः पधामानक्षे इत्यनेन ऋक् नाम रुच् शब्दः, पुरुष शब्दः, अप् शब्दः, धुर् शब्दः, अत्र धुर् इति शब्दः वर्तते। तेन सूत्रेण द्विधुर् इत्यस्मात् समासान्तः अ इति भवति। द्विधुर् अ द्विधुर। अनन्तरम् इदानीं प्रक्रियां पश्यामः। अयं समासान्तः अ इति प्रत्ययः कृतः किल द्विधुर् इत्यत्र यत् उत्तरपदं वर्तते धुर् इति तस्यैव अवयवः नाम कैयटमतं समर्थ्यते केनचित्। अत एव अकारान्त उत्तरपदद्विगुः स्त्रियाम् इष्टः इति। यदा उत्तरपदस्य अयम् अकारः अ इति समासान्तः अवयवः भवति तदानीमेव अकारान्तोत्तरपदः द्विगुः स्त्रियाम् इष्टः इति स्त्रीलिङ्गे प्रयोगः क्रियते। यतः अदन्तद्विगुत्वं वर्तते अत एव द्विगो इति सूत्रेण ङीप् च सिद्ध्यति। अतः द्विधुरी इति रूपं न अस्मिन् रूपे स्त्रीत्वं वा स्त्रीत्वनिमित्तकः ङीब् वा कदा साधयितुं शक्यते इत्युक्ते समासान्तः यदि उत्तरपदावयवः भवति तदानीमेव।
उत्तरपदस्य अनवयवत्वे कथं वा अत्र स्त्रीत्वं स्यात् कथं वा ङीप् स्यात् इत्याक्षेपः। समाधानम् उच्यते, भोः स्त्रीत्वसाधनार्थम् अयं प्रयासः भवद्भिः न कर्तव्यः। नाम द्विधुरी इत्यत्र स्त्रीत्वं वर्तते। कथमित्युक्ते एतावती गुर्वी प्रक्रिया भवता उक्ता, किन्तु स्त्रीत्वं लोकतः एव सिद्ध्यति। अत एव लिङ्गमशिष्यं लोकाश्रयत्वा लिङ्गस्य इति भाष्यकारैः उक्तं वर्तते। अत एव लिङ्गं सर्वदापि लोकप्रयोगम् आश्रित्य प्रवर्तते इत्यत्र प्रमाणं द्विनावम् इति वर्तते। नपुंसकलिङ्गे अस्ति। वस्तुतः द्वयोः नावोः समाहारः इत्यर्थे परवल्लिङ्गं द्वन्द्व तत्पुरुषयोः इति सूत्रानुसारेण नौ इति परं पदम् उत्तरपदम् इति हेतोः अत्र किं स्यात् परवल्लिङ्गं द्वन्द्व तत्पुरुषयोः इति वचनानुसारेण सूत्रानुसारेण स्त्रीलिङ्गे एव अयं समासः नाम न वक्तव्यं, किन्तु द्विनावि तादृशं किं रूपं स्यात्, किन्तु तथा नास्ति। कुतः इत्युक्ते लिङ्गमशिष्यं लोकाश्रयत्वा लिङ्गस्य द्विनावं लोके नपुंसकत्वेन वर्तते तावदेव इति अर्थः। किञ्च पञ्चराजम् इति वर्तते यथा द्विनावं तद्वत्। अत्र अकारान्तोत्तरपदः द्विगुः स्त्रियामिष्ट इति नियमः प्रवर्तते चेत् तर्हि पंचानां राज्ञां समाहारः इत्यत्र राजाः सखिभ्यश्चित् सूत्रं टच् प्रत्ययः यदा कृतः पञ्चराज अयम् अकारान्तः वर्तते, द्विगुसमासश्च वर्तते, स्त्रियामिष्टः इत्येवं रीत्या स्त्रियां प्रयोगः स्यात्। अतः लिङ्गमशिष्यं लोकाश्रयत्वा लिङ्गस्य इति भाष्यकाराणां सिद्धान्तः अत्र समाश्रियते। कुत्र अयम् अंशः वर्तते इति चेत् लिङ्गमशिष्यं लोकाश्रयत्वा लिङ्गस्य इति विषये प्रकृतसूत्रभाष्ये विस्तृतः विचारः वर्तते। समासान्तहितसूत्रभाष्ये विस्तृतः विचारः वर्तते। तत् किञ्चिदिव अत्र प्रदर्श्यते। समासान्ते अन्तः चरमावयवः इत्यत्र नाम समासस्य चरमावयवः भवति इत्यत्र प्रकृतसूत्रस्थं भाष्यं प्रमाणं। यथा भाष्ये एवमस्ति, अन्तग्रहणं किमर्थम् इति प्रश्नः। अन्तः यथा स्यात् नाम समासाः तावदेव अन्तग्रहणं प्रयोजनं किं प्रयोजनम् इत्युक्ते अन्तो यथा स्यात् इति चेत् नैतदस्ति प्रयोजनं प्रत्ययपरत्वेनाप्येतत् सिद्धं। समासान्तः प्रत्ययः यः यः वर्तते स सर्वोऽपि परत्वेन क्रियते। अतः परत्वेन क्रियते चेदपि अन्तत्वेन क्रियते चेत् यत् प्रयोजनं परत्वेन प्रत्ययः परश्च इति क्रियते अतो न दोषः इति चेत् इदं तर्हि प्रयोजनं तद्ग्रहणेन ग्रहणं यथा स्यात् इत्युक्तम्। तद्ग्रहणेन इत्युक्ते समासग्रहणेन अस्य ग्रहणं समास अवयवत्वेन ग्रहणं यथा स्यात् इत्येवं रीत्या तत्र अर्थः वक्तव्यः। अनन्तरम् अन्तशब्दः न उत्तरपदावयवः इत्यत्र शेखरकाराः अन्यदपि प्रमाणं प्रदर्शयन्ति। अन्तः इति सूत्रस्थ भाष्य विरुद्धं च उत्तरपदावयवत्वं नाम समासान्त इति सूत्रे अन्त इति शब्दः उत्तरपदावयवपरः इति स्वीक्रियते चेत् अन्तः इति सूत्रभाष्य विरुद्धमिदं मतम्। अन्तः इति उदात्तस्वरविधायकं सूत्रम्। एवं हि तत्र भाष्यम् अन्तः इति सूत्रे भाष्ये समासस्य अन्तोदात्तत्वम् उत्तरपदस्य वा इति विकल्पः। नाम भोः अन्तः इति सूत्र उदात्तत्वम् उच्यते, समासस्य अन्तः उदात्तः भवति इति वा नो चेत् उत्तरपदस्य उदात्तस्वरः भवति इति वा इति विकल्पे आद्ये नाम समासान्तस्य इति उच्यते चेत् इदं प्रथमकाः इत्यादौ कपः अन्तोदात्तत्वापत्तिम् उक्त्वा नाम इदं प्रथमकाः इत्यत्र कप् प्रत्ययः यः वर्तते नाम इमे प्रथमे येषु ते इदं प्रथमकाः। अत्र कप् यतोहि समासान्तस्य इत्युक्ते इदं प्रथमक इत्यत्र अन्तः भवति ककारोत्तरे वर्तते अकारः, तस्य उदात्तत्वापत्तिम् उक्त्वा भवतु
उत्तरपदस्य वयः इति वदामः इत्युक्ते अन्त्ये न उत्तरपदस्य वयः इत्युक्ते अनृचः इत्यत्र अन्तोदात्तत्व असिद्धिः उभयतापि दोषः इति उभयोरपि प्रकरणेन लक्ष्यानुसारात् क्वचित् उत्तरपदान्तस्य क्वचित् समासान्तस्य उदात्तत्वम् इत्यत्र निर्णयः कृतः। अत्र प्रसंगात् अन्तः इति सूत्रस्थभाष्यं परिशील्यते। किं समासस्य अन्तः उदात्तो भवति आहोस्वित् उत्तरपदस्य इति शंका। कुतः सन्देहः इति चेत् उभयं प्रकृतं तत्र अन्यतरच्छक्यं विशेषयितुम् उभयमपि अत्र आयाति। समासस्य अन्तः इत्यप्यर्थः आयाति, उत्तरपदस्य इत्यप्यर्थः आयाति। अतः एकमेव तत्र विशेषयितुं शक्यते इति चेत् भोः कश्चात्र विशेषः इति चेत् अन्तोदात्तत्वं समासस्य चेत् कपि उपसंख्यानं कर्तव्यम् इहापि यथा स्यात् इदं प्रथमकाः। उत्तरपदस्य अन्तोदात्तत्वे नैसुभ्यां समासान्तोदात्तत्वं वक्तव्यम् अनृचः इति स्पष्टं भाष्यपङ्क्तयः अत्र सन्ति। एतासां पङ्क्तीनाम् अर्थः एव शेखरकारैः निरूपितः। यद्युत्तरपदावयवः नैसुभ्याम् इत्यन्तोदात्तत्वम् अनृचः इति वक्तव्यं भवति इति तदाशयः। अनन्तरम् उत्तरपदावयवः भवति समासान्तः इत्युक्ते दोषान्तरं। कथम् इत्युक्ते स्वरूपसूत्रस्थ भाष्यं तदनाश्रयणे योजयितुं शक्यं। तथा हि कृतद्वन्द्वानां विभक्तौ परतः एकशेषः इति पक्षे कृतद्वन्द्वानां नाम द्वन्द्वे कृते सति विभक्तौ परतः एकशेषः इति एकः पक्षः अस्ति। तदानीं ऋक्च ऋक्च ऋचौ असारूप्यात् एकशेषो न प्राप्नोति इति भाष्यम्। नाम कृतद्वन्द्वानां विभक्तौ परतः एकशेषः इति पक्षे ऋक्च ऋक्च ऋचौ असारूप्यात् एकशेषो न प्राप्नोति इति भाष्यपङ्क्तयः। समासान्तानां समासावयवत्वेपि तत् प्राग्भागस्य विभक्तिपरत्वाभावः तद्विशिष्टस्य तु न स्वरूपवत्वम् इति तद्भावः न च तस्य आनर्थक्ये तदनुक्त्य भाष्यस्य न्यूनता। द्वन्द्वावयवानाम् अर्थवतामेव एकशेषः इत्यर्थे मानाभावात् विशिष्टरूपोपादान अभावेन तत्परिभाषायाः इह अप्रवृत्तेः भाष्यान्तरं तु तादृशं नोपलभ्यते एव इति दिक्। इत्येवं स्वरूपसूत्रस्थ भाष्यमपि सम्पूर्णस्य समासस्यैव अवयवः भवति समासान्तः न तु उत्तरपदस्य इत्यत्र प्रमाणतया स्वीकृतम्। अन्तपदस्य उत्तरपदावयवत्वे स्वरूपसूत्रस्थ भाष्यविरोधः कथम् इति चेत् द्वन्द्वसमासे एकशेषः इति पक्षे तत्र दोषः दर्शितः। कथम् इति चेत् ऋक्च ऋक्च ऋचौ समासान्ते कृते असारूप्याद् एकशेषो न प्राप्नोति इति। अत्र कैयटोपाध्यायः ऋक्पोरब्धुः पधामानक्षे इति समासान्ते नाम समासान्ते अ इति प्रत्यये कृते ऋच ऋच अ अन्तर्वर्तिन्याः विभक्तेः लुकालुप्तत्वात् द्वन्द्वसमासे पूर्वं तत्र विग्रहवाक्ययः सु आसीत् तस्य लुक् जातः। प्रत्ययलक्षण प्रतिषेधात् नास्ति एकविभक्तिपरता इति एकशेषनिमित्तं समुदायात् विभक्तिरुत्पाद्य तस्याञ्च नास्ति सारूप्यम्। कथम् इत्युक्ते तस्य आशयः ऋक्च ऋक्च इदानीं ऋचु सु द्वन्द्वसमासे क्रियते प्रातिपदिकं सुब्लक् क्रियते जागृतेश्वरीताम्। इदानीं ऋक्पोरब्धुः पधामानक्षीति सूत्रेण विधीयमानः अ इति प्रत्ययः यदि उत्तरपदावयवः भवति तर्हि पूर्वपदे ऋच इति वर्तते, उत्तरपदे ऋच इति जातम्। इदानीम् अत्र वस्तुतः स्वरूपाणाम् एकशेषविभक्तिसूत्रेण एकशेषः इष्टः किन्तु सारूप्यं नास्ति। कुतः इत्युक्ते पूर्वपदं वर्तते ऋच इति चकारान्तम्, उत्तरपदं वर्तते ऋच इति अकारान्तम्। अतः सारूप्याभावेन तत्र एकशेषो न स्यात्।
एको हि ऋक्शब्दः अपरः ऋजशब्दः समासान्तः समासस्यैव अवयवः इति अंगीक्रियते चेत् दोषः नास्ति इति। अनन्तरम् अलौकिक विग्रहवाक्येव समासान्तः इति प्रधानभूतोऽयं सिद्धान्तः। स च समासान्तः बहु जस् गोमतु जस् इत्यवस्थायाम् अलौकिके वाक्ये सुपः परस्तादेव ततः पूर्वत्वे तु वाच्यार्थ विरोधः न हि सुब्रहितं समासार्थं किन्तु तद्विशिष्टमेव न च विशिष्टस्य सुबन्तत्वाभावेन सुबन्तात् तद्धितः इति सिद्धान्त विरोधः। तेषामर्थाभावेन परिपूर्णं पदम् इति तन्मूलभूत न्यायस्य अत्र विषयाभावात्। अतएव पुंयोगादि सूत्रे अत्यंत स्वार्थिकानां सुबुत्पत्तेः पूर्वमेव उत्पत्तिर्भाष्ये उक्ता। नागेशस्य अयमाशयः बहवः गोमन्तः यस्य इत्यस्मिन् अर्थे बहुजस् गोमत जस् अनेक सूत्र बहुरी समासा प्रातिसंज्ञा सुब्लक्। सैशिकः कप् विग्रह दशायां सुपः परस्तात् विग्रहवाक्य दशायामेव न तु पूर्वं। कुतः इत्युक्ते न हि सुब्रहितं समासार्थं वाक्यं किन्तु तद्विशिष्टमेव। जाग्रते श्रूयतां बहु वस्तुतः बहुगोमत्कः इति वर्तते चेत् अत्र सैशिकः यः कप् शेषाद्विभाषा विग्रहवाक्यदशायां सुपः परस्तात् न तु पूर्वं न हि सुब्रहितं समासार्थं वाक्यं किन्तु तद्विशिष्टमेव। अत्र प्रश्नः विशिष्टस्य सुबन्तत्वेन सुबन्तात् तद्धितोत्पत्तिरिति सिद्धान्त विरोधः। सुबन्तः कः भवति इत्युक्ते विशिष्टः नाम समुदायः। सुबन्तात् तद्धितोत्पत्तिः इति सिद्धान्तः वर्तते। तत् सिद्धान्त विरोध इदानीम् आयाति इत्युक्ते समाधानम् एतत् सिद्धान्त मूलभूतस्य स्वार्थे परिपूर्णम् इति न्यायः। अतः इति न्यायः अत्र न प्रवर्तते। अतएव अत्यन्त स्वार्थिकानां सुपः पूर्वमेव उत्पत्तिः इति पुंयोगादाख्यामिति सूत्रे भाष्ये उक्तम्। किञ्च नाम समासार्थं यद्वाक्यं तत् विग्रहः। किञ्च समासान्त प्रकरणे न्याप्रातिपदिकात् इत्यस्यापि असम्बन्धः तस्याम् अवस्थायां वाक्यस्य अप्रातिपदिकत्वात् तत्र कबुत्पत्तिकाले एव तत्पूर्वभागस्य समास संज्ञा विरोधाभावात् समासान्तस्य च तद्वाक्यावयवत्वेन तद्ग्रहणेन ग्रहणात् बहुकुमारीक इत्यादौ उपसर्जन स्त्री प्रत्ययान्त प्रातिपदिका अभावात् न ह्रस्वः। कप् ह्रस्वात् अन्तरङ्गतरः तादर्थ्यात् ताच्छब्द्यम्। समासान्त प्रकरणे नागेशोपाध्यायनमाशयः समासान्त प्रकरणे प्रातिपदिकारः न तस्याम् अवस्थायां बहु जस् कुमारी जस् इति वाक्यस्य न प्रातिपदिकत्वमिति हेतोः कबुत्पत्तिकाले एव नाम बहु जस् कुमारी जस् कबुत्पत्तिकाले एव नदृतश्च इति सूत्रेण कप् नाम नदृतश्च इति सूत्रेण तत्पूर्वभागस्य नाम अलौकिक विग्रहवाक्यस्य समासत्वे न किञ्चित् बाधकम्। अतः विग्रहवाक्यं यद्वर्तते विग्रहवाक्यमपि समासत्वेन स्वीक्रियते। कप् तद्वाक्यावयवत्वेन तद्ग्रहणेन गृह्यते। एतावता इदानीं समासः कः इत्युक्ते जाग्रते श्रूयतां समासस्य सिद्ध्यर्थं यत् विग्रहवाक्यं कल्पितम् अलौकिकं विग्रहवाक्यं बहुजस् कुमारी जस् तत्र विग्रहवाक्येपि समासत्व व्यवहारः वर्तते। अतः तत्र यः कप् क्रियते तद्वाक्य अवयवत्वेन तद्ग्रहणेन गृह्यते नाम वाक्यावयवत्वेन गृह्यते इत्युक्ते समासावयवत्वेन गृह्यते इत्यर्थः। अत्र मया कश्चन दृष्टान्तः अत्र प्रदर्श्यते। वस्तुतः ग्रन्थे नास्ति। इदानीं दादाग्भदाप् इति सूत्रेण दाधातुः घुसंज्ञा वर्तते। यथा दापयति घुसंज्ञा अस्ति इति हेतोः तत्र पुगागमः इत्यादि कार्यं प्रवर्तते। प्रणिदापयति इति वर्तते। इदानीम् अत्र नेर्गद इत्यादिना सूत्रेण णत्वमिष्टं प्र नि इत्युपसर्गद्वयपूर्वक धातुः अयं निजन्तः। अत्र नि इत्युपसर्ग घटकः यः नकारः तस्य णत्वमिष्टं किन्तु
घुसंज्ञकः धातुः इत्युक्ते निर्गद पत नद पद घु घुसंज्ञ इत्युक्ते धातुः घुसंज्ञ किन्तु अवयवः अत्र पकारः योजितः अस्य घुसंज्ञा कथम् इति चेत् यदा आगमास्तद्गुणीभूतास्तद्ग्रहणे दृश्यन्ते इति परिभाषाम् आश्रित्य धातोः अवयवः यः पुगागमः सोऽपि धातुत्वेन ऊह्यते तेन तत्र धातोः शुद्धस्य यथा घुसंज्ञा पुक् सहितस्यापि घुसंज्ञा वर्तते इति यथा भवति तद्वत् अत्रापि बहुजस्य कुमारीजस्य इति वाक्यस्य यथा समासत्वम् एवं तदवयवत्वेन समासान्तस्यापि कपः अपि तत्त्वेन ग्रहणं भवति इति अर्थः। अत्र प्रश्नः भोः कप् प्रत्ययः वाक्यावयवः भवतु किन्तु समासग्रहणेन तस्य ग्रहणं कथम् इति चेत् समाधानं वाक्यस्यैव समासत्व विधानात्। भोः समासः इत्युक्ते कुतश्चित् आकाशात् न पतितः किं तर्हि बहुजस्सु कुमारीजस् इति यद्वाक्यं वर्तते तस्मादेव अयम् इति हेतोः अत्र ताच्छब्द्यम् अत्र स्वीक्रियते इति हेतोः तादर्थ्यात् ताच्छब्द्यम् इति हेतोः विग्रहवाक्यस्यापि समासत्वेन व्यवहारः वर्तते इति। अत्र प्रश्नः बहुकुमारी इत्यादौ ह्रस्वः भवति वा कप् भवति वा इति प्रश्नः। इदानीं बहवः कुमार्यः यस्यां सा बहुरी समासः प्रातिसंलग्न इति बहुकुमारी इदानीं कार्यद्वयं प्राप्नोति। किं तत् कार्यद्वयम् इत्युक्ते गोस्त्रियोर्विसर्जयित सूत्रेण ईकारस्य ह्रस्वः प्राप्नोति न द्र्युतश्च इति सूत्रेण कप् अपि प्राप्नोति। अतः किम् अत्र ह्रस्वः क्रियते वा कप् वा इति चेत् अन्तरङ्गत्वात् कप् प्रत्ययः एव भवति। अन्तरङ्गतरत्वात् कप् प्रत्ययः भवति। अत्र भाष्यं प्रमाणं कथम् इति चेत् कस्मिन् प्रसङ्गे इदमुक्तम् इत्युक्ते गोस्त्रियोर्विसर्जनसूत्रेण ह्रस्वः विहितः कप् प्रत्यये सति बहुकुमारी बहुवृषली इत्यत्र ह्रस्वः प्राप्नोति। अतः कपि ह्रस्वस्य प्रतिषेधो वक्तव्यः इति वार्तिकारणमाश्रयः। भाष्यकारेण उक्तं वा भोः अस्य निवारणोपायः पूर्वम् उक्त एव। किमुक्तं कपि कृते अनन्त्यत्वात् ह्रस्वत्वं न भविष्यति इति। कप् यदा क्रियते बहुकुमारी क इति जातम् अन्ते दीर्घः नास्ति इति हेतोः तत्र ह्रस्वस्य यतोहि क इति अन्ते भवति चेत् तत्र स्त्रीप्रत्ययान्तशब्दः अन्ते नास्ति इति हेतोः ह्रस्वस्य प्रसक्तिः एव नास्ति इति। तदुपरि इदमह्य सम्प्रदार्यं कप् क्रीतां ह्रस्वत्वमिति भवता उच्यते कपि कुरुते सत् अनन्त्यत्वात् ह्रस्वत्वं न भविष्यति। तत्र इदानीम् अस्माभिरालोचनीयं किमत्र बहुकुमारी इत्यत्र कप् कर्तव्यो वा उत ह्रस्वो वा इति। किमत्र कर्तव्यम् इत्युक्ते परत्वात् कप् इत्युक्तं। सत्यं कप् परत्वात् भवति किन्तु अन्तरङ्गं ह्रस्वत्वम् इति तदुपरि शङ्का। तत्र समाधानम् अन्तरङ्गतरः कप् प्रत्ययः इति। एतावता किं जातं यदा अन्तरङ्गतरत्वात् कप् प्रत्ययः क्रियते चेत् अत्र कप् प्रत्ययान्तः नाम स्त्री प्रत्ययान्तः शब्दः नास्ति इति हेतोः गोस्त्रियोर्विसर्जनसूत्रेण तत्र ह्रस्वस्य सम्भवः नास्ति। अत्र कैयटोपाध्यायः समासान्त इति वचनात् कबेव समासान्तः स्त्री प्रत्ययान्तं न प्रातिपदिकम् परत्वात् कपिति सावकाशश्च कप् कुत्र बहुयवागूकः इत्यादौ नायम् ऊङन्तः। इदानीं प्रश्नः बहुयवागू नाम बह्वी यवागूः यस्मिन् सः बहुयवागूकः। अत्र तु स्त्री प्रत्ययान्तत्वात् ह्रस्वः प्राप्नोति इति न। कुतः इत्युक्ते यवागू इति शब्दे यः ऊकारः अयम् ऊङन्तः नास्ति। ऊङुतः इति सूत्रेण ऊङन्तः नास्ति इति हेतोः नायं स्त्री प्रत्ययान्तः। यदा स्त्री प्रत्ययान्तः नास्ति गोस्त्रियोर्विसर्जनसूत्रेण तत्र ह्रस्वः नास्ति इति हेतोः कप् तत्र चरितार्थः। ह्रस्वस्य अभावेन कप् तत्र चरितार्थः इति भाष्ये अयं समन्वयः। न चायं कप् समासान्तः इत्युच्यते तादर्थ्यात् ताच्छब्द्यं भविष्यति। न च अयं कप् समासान्तः इत्युच्यते
इति चेत् न विग्रहवाक्ये अयम् अन्तः समासान्तः कथमित्युक्ते तादर्थ्यात् ताच्छब्दं भविष्यति नाम समासार्थं कल्पितं यद् विग्रहवाक्यं तत् समासत्वेन गृह्यते इत्यर्थः। अनन्तरं समासः सर्वदापि समासान्तप्रत्ययं निरीक्षते इति परमसिद्धान्तोऽयं। तदुक्तं येषां पदानां न समासः न तावत् तेषाम् अन्यद् भवति कमब्दावत् प्रतीक्षते इति भाष्यं। येषां पदानां न समासः न तावत् तेषाम् अन्यद् भवति कपं तावत् प्रतीक्षते। कप् प्रत्ययः यावत्पर्यन्तं नायाति तावत्पर्यन्तम् अयं समासः तं कपं प्रतीक्षते निरीक्षते इति। तेन अनेन भाष्येण स्पष्टं तथा अभिधानात् तत्र आद्यस्य तत्र येषां पदानां न समासः न तावत् तेषाम् अन्यद् भवति कपं तावत् प्रतीक्षते इति वाक्ये द्वौ तावत् शब्दौ स्तः। पुनरपि पश्यन्तु, येषां पदानां न समासः न तावत् तेषाम् अन्यद् भवति तत्र तावत् शब्दः अस्ति। कपं तावत् प्रतीक्षते इत्यत्र तावत् शब्दः अस्ति। तत्र आद्यस्य तावद् इत्यस्य कपः प्रथमम् इत्यर्थः। अन्यत् न तावत् तेषाम् अन्यत् अन्यत् नाम समाससंज्ञारूपं न भवति इत्यर्थः। कपासः स्वभवनाय नाम कप्रत्ययेन सह समासत्वसिद्ध्यर्थं कपं पश्यति कप् कदा आयाति इति। पूर्वं स्वप्रवृत्तौ हि तदर्थकवाक्याभावेन कप् शास्त्रवैयर्थ्यभिः तद्भवनकालप्रतीक्षा। अयं समासः किमर्थं कपं निरीक्षते इत्युक्ते कप्रत्ययविधायकानि सूत्राणि बहूनि सन्ति। यदि समासत्र आदौ भवति चेत् तेषां वैयर्थ्यापत्ति इति धिया तद्भवनकालप्रतीक्षा। अन्यथा तदनपेक्षत्वेन कप्रतीक्षोक्तिः अत्यन्तासङ्गता स्यात्। अतएव प्रत्ययस्थानसूत्रभाष्योदाहृते बहुचर्मिका इत्यादौ आपः सुबः परत्वाभावात् इत्वसिद्धिरिति दिक्। गोस्त्रियोर्भसजस्य सूत्रे भाष्यस्था पंक्तिः एषा येषां पदानां न समासो न तावत् तेषाम् अन्यद् भवति कपं तावत् प्रतीक्षते इति। तदत्र व्याख्यातं समुदायापेक्षस्य ह्रस्वस्य अपेक्षया अवयवापेक्षः कप् अन्तरङ्गः। अत्र द्वौ तावत् शब्दौ आद्यस्य कपः पूर्वम् इत्यर्थः। अन्यत् समासशास्त्रं कपं प्रतीक्षते नाम समासान्तवैयर्थ्यभिः तद्भवनकालं तत्र समासान्तः कदा वा आयात् तद्भवनकालं तदुत्पत्तिकालं भवनमित्यतु तदुत्पत्तिकालं प्रतीक्षते निरीक्षते। एवञ्च कप् प्रत्ययेन समकालं तत्पूर्वभागस्य समाससंज्ञा न तु कपं त्यक्त्वा इति। प्रत्ययस्थात्कात् पूर्वस्याप्यसवैतसूत्रस्य भाष्यमपि अत्र प्रमाणं बहुचर्मिका इत्येतसिद्ध्यर्थम् इदम् अत्यन्तं प्रमाणतया स्वीकर्तुं शक्यते। एवं स्थिते एतावता समासान्तशेषत्वेन यः पाठः स तु अतीतः। सम्प्रति अविभावे शरत्प्रभृतिभ्यः सूत्रस्य लघुव्याख्यानम्। अष्टाध्याय्यां पंचमाध्यायस्य चतुर्थे पादे 7+100 सूत्रमिदम् अविभावे शरत्प्रभृतिभ्यः इति द्विपदं सूत्रमिदम्। अव्ययीभावे शरत्प्रभृतिभ्यः शरत् प्रभृति येषां ते शरत्प्रभृतयः तेभ्यः शरत्प्रभृतिभ्यः। अत्र समासान्ताः इत्यधिक्रियते राजाः सगिभ्यश्च सूत्र टच् इति पदमनुवर्तते। शरत् प्रभृति येषां तेभ्यः इति। तथा च शरदादिभ्यः टच् समासान्तः विभावे इति सूत्रार्थः। यथा उपशरदं पूर्वमुक्तं शरदः समीपे इत्यर्थे अविभाव समासे उपशरद इति जाते। इदानीं शरद नाम शरद अन्ते अस्ति इति हेतोः अविभावे शरत् प्रभृतिभ्यः इति सूत्रेण टच् समासान्तः भवति उपशरद उपशरद। समुदायात् सुप्रत्यये अव्ययादाप्सु सूत्र लुक् प्राप्तः किन्तु नावीभाव ततोपञ्चमेद सूत्रेण लुक् न भवति। तत्र सुप्स्थाने अमादेशे पूर्वरूपे च उपशरदम् इति भवति इति। अस्मिन् सूत्रे एकं गणसूत्रं वर्तते यथा प्रतिपरसमनुभ्यो अक्षिणः इति। प्रतिपर सम अनु एतेभ्यः परः यः अक्षिशब्दः तस्मात् टच् प्रत्ययो भवति। यथा प्रत्यक्षं परोक्षं प्रति अक्षि यणादेशे प्रत्यक्षि आ अनेन गणसूत्रेण प्रत्यक्षि आ यस्य इति च सूत्रेण तत्र इकारस्य लोपे प्रत्यक्ष अप्रत्यक्ष सुप्रत्यमादेशे भवति प्रत्यक्षम्। एवमेव परोक्षम् इत्यत्रापि
प्रक्रिया प्रत्यक्षे नाम प्रत्यक्षम् इत्यत्र लक्षणेनाभिप्रति आभिमुख्ये इति सूत्रेण अवीभावः नाम लक्षणे आभिमुख्यं नाम अक्षिणोः प्रति इत्युक्ते आभिमुख्यम् इत्यस्मिन् अर्थे लक्षणेनाभिप्रति आभिमुख्ये इति सूत्रेण प्रत्यक्षे इत्यत्र अवीभावसमासे निष्पन्ने सति अनेन गणसूत्रेण अत्र टच् प्रत्ययः भवति। परोक्षे अत्र जावर्थ द्रष्टव्यं यथा प्रत्यक्ष शब्दे लक्षणेनाभिप्रति आभिमुख्ये इति सूत्रेण अवीभावसमास उक्तः तद्रीत्या वस्तुतः परोक्ष शब्दे अवीभावविधायकं किमपि नास्ति किन्तु गणसूत्रे जाग्रते श्रूयतां प्रतिपरसमनुभ्योक्षणः इत्यत्र परशब्दात् परः यः अक्षिशब्दः तस्मात् परस्य टच भवति अव्ययीभावसमासे इत्युक्तत्वात् सामर्थ्याद् अव्ययीभावः। एवं स्थिते परोक्षे लिट् इति सूत्रे निपातनात् परस्य ओकारः नाम अत्र किं जातं परोक्ष इत्यत्र वस्तुतः पर अक्षि इति स्थिते टच प्रत्ययः क्रियतां भवतु अक्ष इत्यत्र सम्पाद्यतां पर अक्ष इदानीं वस्तुतः पराक्ष इति भवेत् किन्तु परोक्षे लिट् इति निपातनात् परस्य ओकारः पर इत्यत्र अन्ते यः अकारः वर्तते तस्य ओकारादेशः परो अक्ष एकपदसूत्रेण पूर्वरूपं भवति परोक्षम् इति। अव्ययीभावश्च इति सूत्रानुसारेण नपुंसके अयं प्रयोगः भवति परोक्षम् इति। सत्यं प्रत्यक्षं परोक्षं क्लीबे तर्हि परोक्षा क्रिया इति प्रयोगः वर्तते स्त्रीलिङ्गे कथम् इत्युक्ते तत्र परोक्षम् अस्याम् अस्ति इति परोक्ष इति अर्ष आदिभ्योचित सूत्रेण मत्वर्थीयः अच् प्रत्ययः प्रवर्तते तेन स्त्रीलिङ्गे प्रयोगः सिद्ध्यति। अत्र शेखरकारः अथ अव्ययीभावे असाधारणसमासान्तानाः अव्ययीभावे अव्ययीभावे उत्तरपदतया वर्तमानीयच्छब्दादि प्रकृतिसुबन्तं तदन्तात् टच् स च समासार्थविग्रहवाक्यस्य अन्तावयवः इत्यर्थः राजाः इत्यतस्तज् इति अनुवर्तते। अन्नन्ताद् अव्ययीभावाद् इत्यादि फलितार्थप्रत्ययः कथञ्चिन्नेयम् अत्र गणे ये झयन्ताः तेषां झयः इति विकल्पे प्राप्ते नित्यार्थः पाठः इति केचित् प्रत्यक्षमिति लक्षणेनाभिप्रति इति समासः। एवं परोक्षमिति इन्द्रियाजन्यज्ञानविषये तु अर्ष आद्यजन्तः प्रयोगः नन्वत्र अव्ययीभाव अप्राप्तिः अतः सामर्थ्यात् पूर्वमुक्तं परस्य ओकारेति परशब्दस्य औकार अन्तादेश इत्यर्थः एङः पदात् सूत्रेण पूर्वरूपं भवति। एवं स्थिते परस्य ओकारे नाम परस्य उकारे इत्यः पाठः वर्तते तदानीं परस्य अक्षिशब्दस्य इत्यर्थः। इदानीं किं पर अक्ष इति वर्तते परस्य इत्युक्ते अनयोर्द्वयोः पदयोः परं यत् पदम् अक्षि इति तत्र अकारस्य उकारादेशः इत्यर्थः। तथा च परा उक्ष आद्गुणीयसूत्रेण गुणः अर्ष आद्यचि इति धर्मपरात् इत्यर्थः। अत्र गणसूत्रे परग्रहणं प्रक्षिप्तम् इति परोक्षीयसूत्रस्थ भाष्यकयट स्परसः तत्र हि समासान्तोऽपि निपातनात् साधितः। अत्र नागेशाशयः एवं रीत्या प्रदर्शितः। एवं स्थिते स्पष्टः आशयः गिरेश्च सेनगस्य इति सूत्रं तस्य आदौ लघुव्याख्यानम् अष्टाध्याय्यां पञ्चमाध्यायस्य चतुर्थे पादे 12,100तमं सूत्रमिदं गिरेश्च सेनगस्य इति गिरेः च सेनगस्य त्रिपदं सूत्रमिदम्। अत्र अवीभावे शरत्प्रभुद्भिदसूत्रात् अवीभाव इति पदम् अनुवर्तते। एवं राजाः सज्ञभ्यस्तसूत्रात् टच् इति पदम् अनुवर्तते। गिरेः इति पञ्चमी एतदनुसारेण अनुवृत्तः अवीभाव इत्यपि पञ्चम्यन्ततया अपरिणम्यते। तथा च गिर्यन्ताद् अव्ययीभावात् विशेषणविशेषभावः तेन तदन्तविधिः गिरि इति अन्ते यस्मिन् अवीभावे अन्ते भवति गिरि इति तत्र विकल्पेन टच् सेनकस्य इति वर्तते सेनकस्य मते टच् प्रत्ययः भवति। तथा च इदानीं गिरेः समीपीत्यर्थे उपगिरि इति अव्ययविभक्ति इत्यादिना सूत्रेण सामीप्यर्थ अव्ययीभावसमासः कृतः। प्रकृते अनेन सूत्रेण विकल्पेन टच् प्रत्ययः यदा क्रियते उपगिरि यस्य इति च अकारलोपे कृते सति उपगिरि उपगिर सुप्रत्ययमादेशे पूर्वरूपे नाम नावीभाव समादेशे पूर्वरूपे च उपगिरम् पक्षे टजभः उपगिरि इति सिद्ध्यति।
अत्र नपुंसकात् अन्यतरस्यामिति अन्यतरस्यामित्यनुवर्तमाने भोः वस्तुतः सेनकस्य नाम सेनकस्य मते टच् प्रत्ययः भवति तेन इतरेषां मतेन भवति इति वैकल्पिकोऽयं टच् प्रत्ययः तदर्थं सेनकस्य इति किमर्थं नपुंसकात् अन्यतरस्यामिति सूत्रात् अन्यतरस्य इत्यनुवर्तते किल इति चेत् भवदुक्तं सत्यं ततः एव अनुवर्तमाने पूजार्थं सेनकस्य ग्रहणम् इति दीक्षितस्य आशयः। एवं स्थिते नागेशोपाध्याय वदन्ति अन्यतरस्याङ्ग्रहणमत्र नानुवर्तते इति पूजार्थमिति वा इति वक्तव्ये तत् पूजार्थमपि इत्यर्थः अन्यतरस्याङ्ग्रहणस्य तु स्वरितत्वं नास्त्येव अतएव नदी पौर्णमासी इति सूत्रे नदी शब्देन विशेषाणां ग्रहणे शरदादिषु विपाट् शब्दपाठस्य ज्ञापकत्वमुक्तं संख्यासंज्ञा सूत्रे भाष्ये नदी इत्यादेर्वैकल्पिकत्वे नित्यत्वाय पाठस्य आवश्यकतया ज्ञापकत्व आसंगते स्पष्टैव तत्र जयन्तपाठस्तु प्रपञ्चार्थः तत्र नदी संज्ञकस्य न ग्रहणं पौर्णमास्यादि ग्रहणात् न च अशब्द संज्ञेति निषेधा स्वरूपस्य ग्रहण न स्यादिति वाच्यं लक्ष्यानुसारेण सामर्थ्येन च तस्य अत्र त्यागात् अतएव तत्सूत्रे भाष्ये प्रत्याख्यातम् इति प्रामाणिकाः अत्र सेनकग्रहणं पूजार्थम् इति मूलम् नम गिरेश्च वा इति वक्तव्ये इत्यर्थः नम दीक्षितोक्तरीत्या अन्यतरस्याङ्ग्रहणे इत्यनुवर्तमाने इत्येवं रीत्या न वक्तव्यं कुतः इत्युक्ते नपुंसकात् अन्यतरस्यां सूत्रे अन्यतरस्य पदे स्वरितत्वं नास्ति स्वरितत्वं क्रियते चेत् स्वरितेनाधिकारः इति अनुवृत्तिः स्यात् तत्र स्वरितत्वं नास्ति अतः गिरेश्च वा इति वक्तुं शक्यते तर्हि सेनग्रहणं किमर्थम् इत्युक्ते पूजार्थमित्येव तत्र वक्तव्यं संख्यासूत्रस्थं भाष्यमत्र प्रमाणं भवति कथम् इत्युक्ते यदि तर्हि कृत्रिमाकर्तृमेव कृत्रिमेकारसम्प्रति इति न्यायः तत्र प्रस्तुतः तस्मिन् अवसरे यदि तर्हि कृत्रिमाकर्तृमेव कृत्रिमेकारसम्प्रतियो भवति नदी पौर्णमास्याग्रणीभ्यः अत्रापि प्रसज्येत यदि नाम अत्र नदी इति शब्दः वर्तते कृत्रिमेव कृत्रिमेकारसम्प्रति इत्युक्ते नदी पौर्णमास्याग्रणीभिः सूत्रे नदी शब्देन कृत्रिमम् इत्युक्ते यूस्त्र्याख्यो नदी ईदन्त ऊदन्तयोर्ग्रहणं प्राप्नोति इति उक्तम् समाधानं पौर्णमास्याग्रहणी ग्रहण सामर्थ्यान्न भविष्यति भोः यदि नदी शब्देन भौदुक्तरीत्या यूस्त्र्याख्यो सूत्रोक्त दीर्घ ईदन्तस्य दीर्घ ऊदन्तस्य नित्यस्त्रीलिङ्गस्य ग्रहणं स्यात् तर्हि पौर्णमासी दीर्घ ईदन्तः आग्रहाणि दीर्घ ईदन्तः स्त्रीलिङ्गः तर्हि नदी शब्देन तयोरपि ग्रहण संभवे पुनः तयोरुभयोः ग्रहण सामर्थ्यात् अत्र नदी शब्देन कृत्रिमे कार्यसम्प्रतिः न भविष्यति भवतु तद्विशेषेभ्यस्तर्हि प्राप्नोति नदी पौर्णमास्याग्रणीभिः सूत्रे नदी शब्देन नदी विशेषः नदीवाचकः गंगा यमुना कृष्णा गोदावरी इत्यादीनां प्राप्नोति चेत् अत्रापि आचार्यप्रवर्तिर्ज्ञापयति तद्विशेषेभ्यो न भवति इति यदयं विपाड् शब्दं शरत्प्रभृतिषु पठति इति अत्रापि तद्विशेषेभ्यो न भविष्यति यतः अत्र शरदादिगणे वस्तु विपाट् शब्दं शरत्प्रभृतिषु पठति इति वस्तुतः नदी इत्युक्ते विपाट् विपाशु विपाशा विपाट् इति नदी विशेषः यथा भौदुक्तरीत्या गंगा यमुना इत्यादीनां ग्रहणं स्यात् विपाट् नदी विशेषः तस्यापि तत्र ग्रहणं प्राप्तमेव एवं प्राप्ते सति शरदादिगणे नदीवाचकस्य विपाट् शब्दस्य ग्रहणं व्यर्थं स्यात् तद्व्यर्थं सत् किं ज्ञापयति तद्विशेषेभ्यः न भवति इति एवं स्थिते अत्र प्रसंगात् संरूपसूत्रस्य प्रत्याख्यानं प्रदर्शितम् नदी पौर्णमास्याग्रणीभ्यः इत्यत्र यूस्त्र्याख्यो नदी सूत्र विहितस्य नद्याः ग्रहणं नास्ति यदि तथा स्यात् चेत् ऊ पौर्णमास्याग्रणीभ्यः इति स्यात् ऊ नाम नदी संज्ञकमेव गृह्यते पौर्णमास्याग्रहणे साः चर्यात् किन्तु तस्य ग्रहणं नास्ति अत्र प्रश्नः भोः ऊ इति उच्यते चेत् भौतिकरीत्या कदाचित् स्वरूपग्रहणं स्यात् नाम ऊ इति शब्दात् ऊ इति आनुपूर्वी ऊ इति शब्दात् नदी पौर्णमासी इति शब्दात् आग्रहण इति शब्दात् इति ऊ इति स्वरूपग्रहणं स्यात् इति चेत् भोः स्वरूपग्रहणं कथं भवति स्वरूपं शब्दस्य आशब्दसंज्ञे सूत्रानुसारं किन्तु तत्सूत्रं प्रत्याख्यातम्
अत एव नदीभिश्चेति सूत्रे गंगादीनामेव ग्रहणं भवति। नदी नकारोत्तरवर्ति अकारोत्तरवर्ति दकारोत्तरवर्ति ईत्वरूप आनुपूर्व विशेष विशिष्टं यत् नदी पदं तत् तत्र न स्वीक्रियते, किन्तु गंगा यमुनादीनां ग्रहणं भवति तत्र नदी संज्ञायाश्च। एवं स्थिते लघुशब्देन्दुशेखरस्यैव संज्ञा प्रकरणे सुमरूप सूत्र व्याख्यान अवसरे तत् सूत्र भाष्य प्रत्याख्यान प्रकारः नागेशोपाध्यायः यथा प्रदर्शितः ताः पङ्क्तयः तत्र प्रकरणे विद्यमानाः पङ्क्तयः अत्र उद्ध्रियन्ते। भाष्ये तु अर्थे कार्यस्य बाधेऽपि उपस्थितत्वात् राज्ञ इत्यादौ तज्जन्यबोधे प्रकारतया भासमानस्य राजन् शब्दस्य ग्रहणं भविष्यति व्यर्थं सूत्रम् इति। वस्तुतः इतोपि महता विस्तरेण तत्र पङ्क्तयः सन्ति, किन्तु प्रकृते एतावदेव आवश्यकं ग्रहणं भविष्यति इति व्यर्थं सूत्रं तावदेव। अतः संरूपसूत्रं भाष्ये प्रत्याख्यातमेव। अनया रीत्या एतावता समासादहित सूत्रव्याख्यावसरे समासार्थं कृतं वाक्यमपि समासत्वेन गृह्यते इति विशदीकृतम्। अविभाव शरदपुरभेद सूत्रार्थ विचारावसरे झयन्तानां शब्दानां शरदादिगणे पाठ प्रयोजनं विचारितं। प्रतिपरसवनुभ्योक्षण इति गणसूत्र विचारावसरे परोक्ष शब्द प्रक्रिया निरूपिता। गिरेस्य सेनकस्य इति सूत्रे सेनग्रहण पूजार्थमपि इत्युक्तं। तत्र अन्यतरसां ग्रहणम् इति नानुवर्तते इति नाम स्वरितत्व अभावात् तस्मिन् अवसरे समरूपसूत्रस्य प्रत्याख्यानमपि प्रदर्शितमिति एवमाद्याः अंशाः अस्मिन् पाठे चर्चिताः।